नमः शिवाय। अथ श्री हिमालयकृतं शिवस्तोत्रम्। हिमालय उवाच। त्वं ब्रह्मा सृष्टिकर्ता च त्वं विष्णुः परिपालकः त्वं शिवः शिवदोऽनन्तः सर्वसंहारकारकः त्वमीश्वरो गुणातीतो ज्योतिरूपः सनातनः प्रकृतिः प्रकृतिशश्च प्राकृतः प्रकृतेः परः नानारूपविधाता त्वं भक्तानां ध्यानहेतवे येषु रूपेषु यत्प्रीतिस्तत्तद्रूपं बिभर्षि च। सूर्यस्त्वं सृष्टिजनक आधारः सर्वतेजसां सोमस्त्वं सस्यपाता च सततं शीतरश्मिना वायुस्त्वं वरुणस्त्वं च विद्वांश्च विदुषां गुरुः मृत्युञ्जयो मृत्युमृत्युः कालकालो यमान्तकः वेदस्त्वं वेदकर्ता च वेदवेदाङ्गपारगः विदुषां जनकस्त्वं च विद्वांश्च विदुषां गुरुः मन्त्रस्त्वं हि जपस्त्वं हि तपस्त्वं सत्फलप्रदः वाक्त्वं रागाधिदेवित्वं तत्कर्ता तद्गुरुः स्वयम्। अहो सरस्वती बीजं कस्त्वां स्तोतुमिहेश्वरः। इत्येवम् उक्त्वा शैलेन्द्रस्तस्थौ धृत्वा पदाम्बुजं तत्रोवासतमाबोध्य चावरुह्य वृषाच्छिवः स्तोत्रमेतन्महापुण्यं त्रिसन्ध्यं यः पठेन्नरः मुच्यते सर्वपापेभ्यो भयेभ्यश्च भवार्णवे। अपुत्रो लभते पुत्रं मामेकं पठेद्यदि भार्याहीनो लभेद्भार्यां सुशीलां सुमनोहरां चिरकालगतं वस्तु लभते सहसा ध्रुवम्। राज्यभ्रष्टो लभेद्राज्यं शङ्करस्य प्रसादतः कारागारे श्मशाने च शत्रुग्रस्तेति सङ्कटे गम्भीरेति जलाकीर्णे भग्नपोते विषादने रणमध्ये महाभीते हिंस्रजन्तुसमन्विते सर्वतो मुच्यते स्तुत्वा शङ्करस्य प्रसादतः शङ्करस्य प्रसादतः। त्वं ब्रह्मा सृष्टिकर्ता च त्वं विष्णुः परिपालकः त्वं शिवः शिवदोऽनन्तः सर्वसंहारकारकः त्वमीश्वरो गुणातीतो ज्योतिरूपः सनातनः प्रकृतिः प्रकृतिशश्च प्राकृतः प्रकृतेः परः नानारूपविधाता त्वं भक्तानां ध्यानहेतवे येषु रूपेषु यत्प्रीतिस्तत्तद्रूपं बिभर्षि च। सूर्यस्त्वं सृष्टिजनक आधारः सर्वतेजसां सोमस्त्वं सस्यपाता च सततं शीतरश्मिना वायुस्त्वं वरुणस्त्वं च विद्वांश्च विदुषां गुरुः मृत्युञ्जयो मृत्युमृत्युः कालकालो यमान्तकः वेदस्त्वं वेदकर्ता च वेदवेदाङ्गपारगः विदुषां जनकस्त्वं च विद्वांश्च विदुषां गुरुः मन्त्रस्त्वं हि जपस्त्वं हि। तपस्त्वं सत्फलप्रदः। वाक्त्वं रागाधिदेवित्वं तत्कर्ता तद्गुरुः स्वयम्। अहो सरस्वती बीजं कस्त्वां स्तोतुमिहेश्वरः। इत्येवम् उक्त्वा शैलेन्द्रस्तस्थौ धृत्वा पदाम्बुजं तत्रोवासतमाबोध्य चावरुह्य वृषाच्छिवः। स्तोत्रमेतन्महापुण्यं त्रिसन्ध्यं यः पठेन्नरः मुच्यते सर्वपापेभ्यो भयेभ्यश्च भवार्णवे। अपुत्रो लभते पुत्रं मामेकं पठेद्यदि भार्याहीनो लभेद्भार्यां सुशीलां सुमनोहरां। चिरकालगतं वस्तु लभते सहसा ध्रुवं राज्यभ्रष्टो लभेद्राज्यं शङ्करस्य प्रसादतः। कारागारे श्मशाने च शत्रुग्रस्तेति सङ्कटे गम्भीरेति जलाकीर्णे भग्नपोते विषादने रणमध्ये महाभीते हिंस्रजन्तुसमन्विते। सर्वतो मुच्यते स्तुत्वा शङ्करस्य प्रसादतः शङ्करस्य प्रसादतः। त्वं ब्रह्मा सृष्टिकर्ता च त्वं विष्णुः परिपालकः त्वं शिवः शिवदोऽनन्तः सर्वसंहारकारकः। त्वमीश्वरो गुणातीतो ज्योतिरूपः सनातनः। प्रकृतिः प्रकृतिशश्च प्राकृतः प्रकृतेः परः। नानारूपविधाता त्वं भक्तानां ध्यानहेतवे। येषु रूपेषु यत्प्रीतिस्तत्तद्रूपं बिभर्षि च। सूर्यस्त्वं सृष्टिजनक आधारः सर्वतेजसां। सोमस्त्वं सस्यपाता च सततं शीतरश्मिना। वायुस्त्वं वरुणस्त्वं च विद्वांश्च विदुषां गुरुः। मृत्युञ्जयो मृत्युमृत्युः कालकालो यमान्तकः। वेदस्त्वं वेदकर्ता च वेदवेदाङ्गपारगः। विदुषां जनकस्त्वं च विद्वांश्च विदुषां गुरुः। मन्त्रस्त्वं हि जपस्त्वं हि तपस्त्वं सत्फलप्रदः। वाक्त्वं रागाधिदेवित्वं तत्कर्ता तद्गुरुः स्वयम्। अहो सरस्वती बीजं कस्त्वां स्तोतुमिहेश्वरः। इत्येवम् उक्त्वा शैलेन्द्रस्तस्थौ धृत्वा पदाम्बुजं तत्रोवासतमाबोध्य चावरुह्य वृषाच्छिवः। स्तोत्रमेतन्महापुण्यं त्रिसन्ध्यं यः पठेन्नरः मुच्यते सर्वपापेभ्यो भयेभ्यश्च भवार्णवे। अपुत्रो लभते पुत्रं मामेकं पठेद्यदि भार्याहीनो लभेद्भार्यां सुशीलां सुमनोहरां। चिरकालगतं वस्तु लभते सहसा ध्रुवं राज्यभ्रष्टो लभेद्राज्यं शङ्करस्य प्रसादतः। कारागारे श्मशाने च शत्रुग्रस्तेति सङ्कटे गम्भीरेति जलाकीर्णे भग्नपोते विषादने रणमध्ये महाभीते हिंस्रजन्तुसमन्विते। सर्वतो मुच्यते स्तुत्वा शङ्करस्य प्रसादतः शङ्करस्य प्रसादतः। त्वं ब्रह्मा सृष्टिकर्ता च त्वं विष्णुः परिपालकः। त्वं शिवः शिवदोऽनन्तः सर्वसंहारकारकः। त्वमीश्वरो गुणातीतो ज्योतिरूपः सनातनः। प्रकृतिः प्रकृतिशश्च प्राकृतः प्रकृतेः परः। नानारूपविधाता त्वं भक्तानां ध्यानहेतवे। येषु रूपेषु यत्प्रीतिस्तत्तद्रूपं बिभर्षि च। सूर्यस्त्वं सृष्टिजनक आधारः सर्वतेजसां। सोमस्त्वं सस्यपाता च सततं शीतरश्मिना। वायुस्त्वं वरुणस्त्वं च विद्वांश्च विदुषां गुरुः। मृत्युञ्जयो मृत्युमृत्युः कालकालो यमान्तकः। वेदस्त्वं वेदकर्ता च वेदवेदाङ्गपारगः। विदुषां जनकस्त्वं च विद्वांश्च विदुषां गुरुः। मन्त्रस्त्वं हि जपस्त्वं हि तपस्त्वं सत्फलप्रदः। वाक्त्वं रागाधिदेवित्वं तत्कर्ता तद्गुरुः स्वयम्। अहो सरस्वती बीजं कस्त्वां स्तोतुमिहेश्वरः। इत्येवम् उक्त्वा शैलेन्द्रस्तस्थौ धृत्वा पदाम्बुजं। तत्रोवासतमाबोध्य चावरुह्य वृषाच्छिवः। स्तोत्रमेतन्महापुण्यं त्रिसन्ध्यं यः पठेन्नरः। मुच्यते सर्वपापेभ्यो भयेभ्यश्च भवार्णवे। अपुत्रो लभते पुत्रं मामेकं पठेद्यदि। भार्याहीनो लभेद्भार्यां सुशीलां सुमनोहरां। चिरकालगतं वस्तु लभते सहसा ध्रुवं। राज्यभ्रष्टो लभेद्राज्यं शङ्करस्य प्रसादतः। कारागारे श्मशाने च शत्रुग्रस्तेति सङ्कटे। गम्भीरेति जलाकीर्णे भग्नपोते विषादने। रणमध्ये महाभीते हिंस्रजन्तुसमन्विते। सर्वतो मुच्यते स्तुत्वा शङ्करस्य प्रसादतः। शङ्करस्य प्रसादतः। त्वं ब्रह्मा सृष्टिकर्ता च त्वं विष्णुः परिपालकः। त्वं शिवः शिवदोऽनन्तः सर्वसंहारकारकः। त्वमीश्वरो गुणातीतो ज्योतिरूपः सनातनः। प्रकृतिः प्रकृतिशश्च प्राकृतः प्रकृतेः परः। नानारूपविधाता त्वं भक्तानां ध्यानहेतवे। येषु रूपेषु यत्प्रीतिस्तत्तद्रूपं बिभर्षि च। सूर्यस्त्वं सृष्टिजनक आधारः सर्वतेजसां। सोमस्त्वं सस्यपाता च सततं शीतरश्मिना। वायुस्त्वं वरुणस्त्वं च विद्वांश्च विदुषां गुरुः। मृत्युञ्जयो मृत्युमृत्युः कालकालो यमान्तकः। वेदस्त्वं वेदकर्ता च वेदवेदाङ्गपारगः। विदुषां जनकस्त्वं च विद्वांश्च विदुषां गुरुः। मन्त्रस्त्वं हि जपस्त्वं हि तपस्त्वं सत्फलप्रदः। वाक्त्वं रागाधिदेवित्वं तत्कर्ता तद्गुरुः स्वयम्। अहो सरस्वती बीजं कस्त्वां स्तोतुमिहेश्वरः। इत्येवम् उक्त्वा शैलेन्द्रस्तस्थौ धृत्वा पदाम्बुजम् तत्रोवासतमाबोध्य चावरुह्य वृषाच्छिवः। स्तोत्रमेतन्महापुण्यं त्रिसन्ध्यं यः पठेन्नरः मुच्यते सर्वपापेभ्यो भयेभ्यश्च भवार्णवे। अपुत्रो लभते पुत्रं मामेकं पठेद्यदि भार्याहीनो लभेद्भार्यां सुशीलां सुमनोहरां। चिरकालगतं वस्तु लभते सहसा ध्रुवं राज्यभ्रष्टो लभेद्राज्यं शङ्करस्य प्रसादतः। कारागारे श्मशाने च शत्रुग्रस्तेति सङ्कटे गम्भीरेति जलाकीर्णे भग्नपोते विषादने रणमध्ये महाभीते हिंस्रजन्तुसमन्विते। सर्वतो मुच्यते स्तुत्वा शङ्करस्य प्रसादतः शङ्करस्य प्रसादतः। त्वं ब्रह्मा सृष्टिकर्ता च त्वं विष्णुः परिपालकः त्वं शिवः शिवदोऽनन्तः सर्वसंहारकारकः। त्वमीश्वरो गुणातीतो ज्योतिरूपः सनातनः प्रकृतिः प्रकृतिशश्च प्राकृतः प्रकृतेः परः। नानारूपविधाता त्वं भक्तानां ध्यानहेतवे येषु रूपेषु यत्प्रीतिस्तत्तद्रूपं बिभर्षि च। सूर्यस्त्वं सृष्टिजनक आधारः सर्वतेजसां सोमस्त्वं सस्यपाता च सततं शीतरश्मिना। वायुस्त्वं वरुणस्त्वं च विद्वांश्च विदुषां गुरुः। मृत्युञ्जयो मृत्युमृत्युः कालकालो यमान्तकः। वेदस्त्वं वेदकर्ता च वेदवेदाङ्गपारगः। विदुषां जनकस्त्वं च विद्वांश्च विदुषां गुरुः। मन्त्रस्त्वं हि जपस्त्वं हि तपस्त्वं सत्फलप्रदः। वाक्त्वं रागाधिदेवित्वं तत्कर्ता तद्गुरुः स्वयम्। अहो सरस्वती बीजं कस्त्वां स्तोतुमिहेश्वरः। इत्येवम् उक्त्वा शैलेन्द्रस्तस्थौ धृत्वा पदाम्बुजं तत्रोवासतमाबोध्य चावरुह्य वृषाच्छिवः। स्तोत्रमेतन्महापुण्यं त्रिसन्ध्यं यः पठेन्नरः मुच्यते सर्वपापेभ्यो भयेभ्यश्च भवार्णवे। अपुत्रो लभते पुत्रं मामेकं पठेद्यदि भार्याहीनो लभेद्भार्यां सुशीलां सुमनोहरां। चिरकालगतं वस्तु लभते सहसा ध्रुवं राज्यभ्रष्टो लभेद्राज्यं शङ्करस्य प्रसादतः। कारागारे श्मशाने च शत्रुग्रस्तेति सङ्कटे गम्भीरेति जलाकीर्णे भग्नपोते विषादने रणमध्ये महाभीते हिंस्रजन्तुसमन्विते। सर्वतो मुच्यते स्तुत्वा शङ्करस्य प्रसादतः शङ्करस्य प्रसादतः। त्वं ब्रह्मा सृष्टिकर्ता च त्वं विष्णुः परिपालकः त्वं शिवः शिवदोऽनन्तः सर्वसंहारकारकः। त्वमीश्वरो गुणातीतो ज्योतिरूपः सनातनः। प्रकृतिः प्रकृतिशश्च प्राकृतः प्रकृतेः परः। नानारूपविधाता त्वं भक्तानां ध्यानहेतवे। येषु रूपेषु यत्प्रीतिस्तत्तद्रूपं बिभर्षि च। सूर्यस्त्वं सृष्टिजनक आधारः सर्वतेजसां। सोमस्त्वं सस्यपाता च सततं शीतरश्मिना। वायुस्त्वं वरुणस्त्वं च विद्वांश्च विदुषां गुरुः। मृत्युञ्जयो मृत्युमृत्युः कालकालो यमान्तकः। वेदस्त्वं वेदकर्ता च वेदवेदाङ्गपारगः। विदुषां जनकस्त्वं च विद्वांश्च विदुषां गुरुः। मन्त्रस्त्वं हि जपस्त्वं हि तपस्त्वं सत्फलप्रदः। वाक्त्वं रागाधिदेवित्वं तत्कर्ता तद्गुरुः स्वयम्। अहो सरस्वती बीजं कस्त्वां स्तोतुमिहेश्वरः। इत्येवम् उक्त्वा शैलेन्द्रस्तस्थौ धृत्वा पदाम्बुजं। तत्रोवासतमाबोध्य चावरुह्य वृषाच्छिवः। स्तोत्रमेतन्महापुण्यं त्रिसन्ध्यं यः पठेन्नरः। मुच्यते सर्वपापेभ्यो भयेभ्यश्च भवार्णवे। अपुत्रो लभते पुत्रं मामेकं पठेद्यदि। भार्याहीनो लभेद्भार्यां सुशीलां सुमनोहरां। चिरकालगतं वस्तु लभते सहसा ध्रुवम्। राज्यभ्रष्टो लभेद्राज्यं शङ्करस्य प्रसादतः। कारागारे श्मशाने च शत्रुग्रस्तेति सङ्कटे। गम्भीरेति जलाकीर्णे भग्नपोते विषादने। रणमध्ये महाभीते हिंस्रजन्तुसमन्विते। सर्वतो मुच्यते स्तुत्वा शङ्करस्य प्रसादतः। शङ्करस्य प्रसादतः। त्वं ब्रह्मा सृष्टिकर्ता च त्वं विष्णुः परिपालकः। त्वं शिवः शिवदोऽनन्तः सर्वसंहारकारकः। त्वमीश्वरो गुणातीतो ज्योतिरूपः सनातनः। प्रकृतिः प्रकृतिशश्च प्राकृतः प्रकृतेः परः। नानारूपविधाता त्वं भक्तानां ध्यानहेतवे। येषु रूपेषु यत्प्रीतिस्तत्तद्रूपं बिभर्षि च। सूर्यस्त्वं सृष्टिजनक आधारः सर्वतेजसां। सोमस्त्वं सस्यपाता च सततं शीतरश्मिना। वायुस्त्वं वरुणस्त्वं च विद्वांश्च विदुषां गुरुः। मृत्युञ्जयो मृत्युमृत्युः कालकालो यमान्तकः। वेदस्त्वं वेदकर्ता च वेदवेदाङ्गपारगः। विदुषां जनकस्त्वं च विद्वांश्च विदुषां गुरुः। मन्त्रस्त्वं हि जपस्त्वं हि तपस्त्वं सत्फलप्रदः। वाक्त्वं रागाधिदेवित्वं तत्कर्ता तद्गुरुः स्वयम्। अहो सरस्वती बीजं कस्त्वां स्तोतुमिहेश्वरः। इत्येवम् उक्त्वा शैलेन्द्रस्तस्थौ धृत्वा पदाम्बुजं। तत्रोवासतमाबोध्य। चावरुह्य वृषाच्छिवः। स्तोत्रमेतन्महापुण्यं त्रिसन्ध्यं यः पठेन्नरः मुच्यते सर्वपापेभ्यो भयेभ्यश्च भवार्णवे। अपुत्रो लभते पुत्रं मामेकं पठेद्यदि भार्याहीनो लभेद्भार्यां सुशीलां सुमनोहरां। चिरकालगतं वस्तु लभते सहसा ध्रुवं राज्यभ्रष्टो लभेद्राज्यं शङ्करस्य प्रसादतः। कारागारे श्मशाने च शत्रुग्रस्तेति सङ्कटे गम्भीरेति जलाकीर्णे भग्नपोते विषादने रणमध्ये महाभीते हिंस्रजन्तुसमन्विते। सर्वतो मुच्यते स्तुत्वा शङ्करस्य प्रसादतः शङ्करस्य प्रसादतः। इति ब्रह्मवैवर्ते श्रीकृष्णजन्मखण्डे हिमालयकृतं शिवस्तोत्रं सम्पूर्णम्।